प्रियप्रेक्षकाः अत्र चतुर्ग्रहयोगनिरूपणमेव अहं करोमि। कल्याणवर्मणः सारावल्याः समुद्धृतः 17 अध्यायतमे आगतः चतुर्ग्रहयोगः एव अहमत्र निरूपयामि। अत्र चतुर्ग्रहयोगे आगताः चतुर्ग्रहाः चन्द्रः, कुजः, गुरुः, शुक्रश्च भवति। अत्र त्रयः शुभग्रहाः भवन्ति। सोमः, गुरुः, शुक्रश्च, पापग्रहश्च कुजः। येषां संयोगात् जातः नरः कीदृशः भवति इति आचार्यः अत्र सस्पष्टं सूचयति। विकलायुः सकलत्रः सकलसहः अतीव मानसंयुक्तः प्राज्ञो बहुमित्रसुखः शशिकुजगुरुभार्गवै सहितः। अत्र योगे जातः नरः विकलायुः भवति। विकलम् आयुः यस्य सः विकलायुः, सः रोगी भवति इत्यर्थः। सः शारीरिकक्षमताहीनः भवति, अङ्गवैकल्ययुक्तः भवति इत्यर्थः। पुनः सः नरः सुकलत्रः भवति। शोभनं कलत्रं यस्य सः सुकलत्रः, सः अस्य भार्या शोभना भवति इत्यर्थः। शोभनां भार्यामेव सः नरः गच्छति। अस्य भार्यापदम् अलङ्करोति शोभना भार्या इत्यर्थः। पुनः सः नरः सकलसहः भवति। सः सकलं सहते इति सकलसहः, सः सर्वं सहः भवति इत्यर्थः। सः अतीवमानसंयुक्तः भवति। अतीवमानेन युक्तः भवति, अतीवमानयुक्तः सः अत्यभिमानी भवति इत्यर्थः। पुनः सः प्राज्ञः भवति। प्रज्ञा अस्य अस्ति इति प्राज्ञः। सः बुद्धिमान् भवति, मतिमान् भवति इत्यर्थः। प्रज्ञायुक्तः भवति सः। पुनः सः बहुमित्रसुखः भवति। सः बहुभिः मित्रैः सुखैः च सहितः भवति इत्यर्थः। सः अधिकमित्रसुखयुक्तः भवति इति अस्य वाच्यार्थः। अतः अस्य योगे समीचीन असमीचीन फलानि एव आचार्यः अत्र ददाति। धन्यवादः।